द्वादशोऽध्यायः फलश्रुति। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नेधा प्रणता स्मताम्। ध्यानम् विद्युद्दामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिकरवालकेटविलसद्हस्ताभिरासेविताम् हस्तैश्चक्रतराळिकेटविशिकां चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ नमश्चण्डिकायै। देव्युवाच येभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां भादां समयिष्याम्यसंशयम् मधुकैडभनासं च महिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वत्पदं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्ता न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्। शत्रुभ्यो न भयं तस्य दस्युतो वा न राजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं महत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथाद्रुविदमुत्पादं माहात्म्यं समयेन्मम यत्रैतत्पठ्यते सम्यङ् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतन्माहात्म्यम् उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां यथा कृताम् प्रीतिक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तदा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् ऋभवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम्। शान्तिकर्मणि सर्वत्र तदा दुःस्वप्नदर्शने गृहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गा समं यान्ति गृहपीडाश्च धारुणाः दुःस्वप्नं च नृभिर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकम् शङ्कादभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलहानिकरं परम् रक्षोभूतपिशाचानां पटनादेवनाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम्। पशुपुष्पार्घधूपैश्च गन्धदीपस्तथोत्तमैः विप्राणं भोजनैर्होमै प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैर्प्रधानैर्वत्सरेणया प्रीतिर्मे क्रेदेशास्मिन् सकृतुश्चरिते श्रुते श्रुतं हरति पापानि तथा रोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः
ब्रह्मणा च कृतास्तास्तो प्रयच्छन्तो शुभां मतिम्। अरण्ये प्रान्तरे वाभिधावाग्निस्परिवारितः दस्युभिर्वावृतशून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा कृतेन चाज्ञप्तो वद्यो बन्धकतोऽपि वा आगूर्णितो वा वातेन स्थितः पोते महार्णवे पथत्सु चापि शस्त्रेषु सङ्ग्रामे बृहदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्छेदसङ्कटात् मम प्रभावात् सिंहाद्या दस्यो वा वैरिणस्थिता दूरादेव पलायन्ते स्मरतश्चरितं मम। ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्घाः स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधे जगद्विध्वंसके तस्मिन्महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययुः। एवं भगवती देवी सा नित्याभिः पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तयैतन्मोह्यते विश्वं शैव विश्वं प्रसूयते सायाचिता च विज्ञानं तुष्टा रुद्धिं प्रयच्छति व्याप्तं तयैतत्सकलं ब्रह्माण्डं मनुजेश्वरा महादेव्या महाकाली महामारी स्वरूपया शैवकाले महामारी शैवसृष्टिर्भवत्यजा स्थितिं करोति भूतानां शैवकाले सनातनी भवकाले नृणां शैव लक्ष्मीर्विद्धिप्रदा गृहे शैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सुता सम्भूजिता पुष्पैर्गन्धधूपादिभिस्तदा दधाति वित्तं पुत्रां च मतिं धर्मे तथा शुभाम्। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये भगवती वाक्यं फलस्तुति नाम द्वादशोऽध्यायः।